श्रीधूमावती स्तोत्रम्। श्रीगणेशाय नमः। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम्। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जम्। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां। शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची। शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा संप्लवे भूमधूम्रे। काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम्। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जम्। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची। शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे। काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम्। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जम्। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्ट भीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां। शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची। शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे। काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रोच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलपद्मयोनेः। कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीं। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्ट भीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम् दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम् दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा संप्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रोच्चाटे मारणादौ जन्तूनां मोहने तथा पठेति स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम्। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जम्। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ति चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम् स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम् दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायां दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम् कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीं। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्ट भीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम् चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम् स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभां दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायां दंष्ट्रा रौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः। कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचं चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेति स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु योऽस्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीं नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचं चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम् स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभां दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायां दंष्ट्रा रौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः। सिंहव्याघ्राधिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु योऽस्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटामण्डलपद्मयोनेः। कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रम्। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जम्। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां। शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची। शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे। काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रोच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीं। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्ट भीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचं। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वजविततभुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां। शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची। शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा सम्प्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेति स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायाम्। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलपद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरःशेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ। पायाद्वो वन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्याम्। चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं। कुर्वाणि प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गीम्। नित्यं नित्यप्रसक्तां डमुरुडिमडिमां स्फारयन्तीं मुखाब्जं। पायान्नश्चण्डिकेयं झझमझमझमा जल्पमाना भ्रमन्ती। टन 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 टा रणकटटमटमा नाटघण्टां वहन्ती। स्फें स्फें स्फारकारा टकटकितहसा नादसङ्घट्ट भीमा। लोलं मुण्डाग्रमाला ललहलहलहा लोललोलाग्रवाचम्। चरवन्ती चण्डमुण्डं मटमटमटिते चर्यसन्ति पुनातु। वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं। कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालम्। स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं। संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाभ्यक्तैकवेणी त्रपुमयविलसत्कर्णिकाक्रान्तकर्णा। लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभाम्। दिग्वासारासभेन ग्रसति जगदिदं मायया कर्णपूरा। वर्षिण्याति प्रबद्धा ध्वज वितत भुजा सासि देवी त्वमेव। संग्रामे हेति कृत्वैः सरुधिरदशनैर्यद्भटानां शिरोर्भिर्मालामाबध्यमूर्ध्नि ध्वज वितत भुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः प्रथुतरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरुधिरसदा ताम्रनेत्रा निशायाम्। दंष्ट्रारौद्रे मुखेऽस्मिंस्तव विशति जगद्देवि सर्वं क्षणार्धात्। संसारस्यान्तकाले नररुधिरवसा संप्लवे भूमधूम्रे काली कपालकी सा शवशयनतरा योगिनी योगमुद्रा। रक्तारुद्भिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छिताम्। महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेति स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः। दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजेत्। ह्यन्ते निर्वाणतां व्रजेत्। धूमावती स्तोत्रम संपूर्णम। आज कालरात्रि नवरात्रि के सप्तम दिन में माता धूमावती का यह स्तोत्र श्रवण करने से सभी प्रकार से शत्रुओं से रक्षा होती है, घर में सुख शांति सौभाग्य की प्राप्ति होती है, व्यापार में वृद्धि होती है। आप पाठ अवश्य श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ दुर्गे।